44வது தசகம் நாமகரணம் சாந்திரானந்த ராகம். கூடம் வசுதேவ கிரா கர்த்தும் தே நிஷ்க்ரியஸ்ய சம்ஸ்காராத் ஹிருத்காத ஹோரா தத்வஹ கர்க்கமுனிः त्वद्गृहं विभो गतवान् नन्दोत नन्दितात्मा बृन्दिष्टं मानयन्नमं यमिनां मन्दस्मितार्थमूचे त्वत्संस्कारान् विधातो मुत्सुकति यदुवंसाचार्यवात् श्रुति सुनिभृतमितार्च्य कार्यमिति कथयन् कर्को निर्गतपुलकः चक्रे तव चाग्रगस्य नामानि गदमस्य नाम कुर्वे सहस्रनाम्नो ह्यनन्तानाम्नो वा इति नूनं कर्कमुनिः चक्रे तव नाम रहसि विभो कृषिदातुनकाराभ्यां सन्तानन्दात्मतां किलाभिलभित जगतः कर्षित्वं वा कथयदृषिः कृष्णनाम ते व्यतनोत् अन्यांश्च नामभेदान् व्याकुर्वन्नग्रजे च रामादीन् अतिमानुषानुभावं जगतत् त्वामप्रकाशयन् पित्रे स्निह्यति यस्तव पुत्रे मुह्यति स न मायिकैः पुनः शोकैः दृश्यति यस्य तु स्नयेत् इत्यवदत्ते महत्त्वं ऋषिवर्यः जेष्यति बहुतरदैत्यान् नेष्यति निजबन्धुलोकममलपथम् सोष्यति सुविमलकीर्तिरस्येति भवद्विभूतिं ऋषिरुचे अमूनैव सर्वदुर्गं तरितास्तकृतास्मत् तत्र तिष्ठत्वं हरिरेवेद्य न बिलबन् इत्यादि त्वम् अवर्णयत् स मुनिः कर्केट निर्गतोऽस्मिन् नन्दितनन्दातिनन्दय यमास्नस्त्वं मद्गतमुद्गतकरुणैः निर्गमय श्रीमरुत्पुराधीश सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।